शुक्लां वरदनं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानदग्रान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। महागुरुर्विष्णुर्गुरुर्देवो महेश्वरः साक्षात् तस्मै श्रीगुरवे नमः। भूर्भुक्तिमती सारी किं वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वधूर्भक्तिमती चैनामर्चिता मातपोवनात्। वधूर्भक्तिमती चैनामर्चिता मातपोवनात्। वधूर्भक्तिमती चैनामर्चिता मातपोवनात्। प्रयता प्रातरन्वेतु सायं प्रत्युद्व्रजेदपि। प्रयता प्रातरन्वेतु सायं प्रत्युद्व्रजेदपि। प्रयता प्रातरन्वेतु सायं प्रत्युद्व्रजेदपि। वधूः भक्तिं भक्तिमती च च एनाम् अर्चिता अर्चितामा अर्चितां तपोवन अर्चिताम् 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 आ तपोवनात्। आ तपोवनात्। प्रयता प्रयता प्रातः अन्वे अन्वेतु सायं प्र, प्रत्युत् व्रजे प्रत्युद्व्रजेत् प्रत्युद्व्रजेत् अपि। अन्वेतु अन्वेतु प्रत्युद्व्रजेत्। व्रजेत्। अन्वेतु अन्वेतु कामन्वेतु कामन्वेतु प्रयता सायम् अन्वेतु। न न न वधूः अन्वेतु। वधूः अन्वेतु। कथं भूता सा वधूः। कथं भूता सा भक्तिमती। अर् प्रयता प्रयता कामन्वेतु सायं सायं अर्चिता एनाम् अन्वेतु एनाम् अन्वेतु। स्थिताम् एनाम् अन्वेतु कस्मात् आतपोवनात्। तपोवनात्। प्रातः अन्वेतु सायं प्रत्युद्गच्छेदपि। तर्हि वधूः भक्तिमती वधूः प्रयता सती अर्चिताम् एनाम् आतपोवनात् अन्वेतु प्रातः अन्वेतु सायं प्रत्युद्गच्छेदपि। तर्हि अत्र किमुच्यते इयं भक्तिमती वधूः नाम किं सुदक्षिणा। भक्तिमती प्रयता सती प्रयता नाम किं शुद्धा सती। आफ्टर कंप्लीटिंग ऑल हर डेली दिस थिंग एनाम अर्चिताम अर्चिताम नाम गंधादिभिः अर्चिताम एनाम नाम अस्याः अर्चनं कृत्वा गोः अर्चनं कृत्वा एनाम गाम आतपोवनात् नाम फ्रॉम द तपोवन अनुगच्छतु प्रातः अन्वेतु
अनु एतु नाम अनुगच्छतु प्रातः अनुगच्छतु सा यत्र गच्छति इयमपि गच्छेत् यथा दिलीपस्य कृते तद्वदेव अनन्तरं सायं प्रत्युद्गच्छेदपि सा यदा सायंकाले पुनः आश्रमं आगच्छति प्रत्यागच्छति तदा तया सह पुनः प्रत्यागच्छेदपि इति न केवलं दिलीपस्य कृते इदं व्रतं परं गोः अनुसरणं यदस्ति तत् सुदक्षिणायाः अपि व्रतं भवतु इति उक्तम् वधूः अवगतं अ, खलु अ, न तमिळ् इङ्ग्लिश् देवलीये ಇಲ್ಲ ಇಲ್ಲ ಫುಲ್ वधूः अ, ऊकारान्त स्त्रीलिङ्ग वधू शब्दस्य अ, अ, प्रथमा विभक्ति एकवचनान्त प्रथमाविभक्ति एकवचनान्तं रूपं भक्तिमती ईकारान्त स्त्रीलिङ्ग भक्तिमती शब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपं च अव्ययपदं येनां अ, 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 दकारान्त अ, एतत् अ, अ, एषा लिङ्गं एता स्त्रीलिङ्गं वा एषा एते एताः दकारान्त स्त्रीलिङ्ग एतत् शब्दस्य द्वितीया विभक्ति विभक्ति एकवचनान्त एकवचनान्तं भवति तपोवनात् अकारान्त नपुंसकलिङ्ग तपोवन शब्दस्य पञ्चमी विभक्ति एकवचनान्तं अर्चिताम् रूपं अर्चिताम् अर्चिताम् आकारान्त स्त्रीलिङ्ग अर्चिता शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपम् आ आ अव्ययम् आङ् इत्यव्ययम् इति तपोवनात् अकारान्त नपुंसकलिङ्ग तपोवन शब्दस्य पंचमी विभक्ति एकवचनान्तं रूपं प्रयता आकारान्त स्त्रीलिङ्ग प्रयता शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं प्रातः प्रातः अव्ययम् अव्यय अन्वेतु अन्वेत् अनु इत्युपसर्गपूर्वक इण् गतौ इण् गतौ इति धातु धातोः लोटि मध्यमपुरुषे एकवचनान्तो एतु लोटि प्रथमपुरुषे एकवचनान्तो एतु एतात् एतां यन्तु एहि एतात् एतं एतं सो प्रथमपुरुषे एकवचनान्तो सायं अकारान्त नपुंसकलिङ्ग साय शब्दस्य सायमपि प्रातः एव सायमपि अन्वयमेव अव्ययमेव प्रत्युद्व्रजेत् प्रति उत इति उपसर्गद्वयपूर्वक व्रजधातोः विधिलिङ्गे प्रथमपुरुषे एकवचनम् अपि अपि अव्यय एकवारं श्लोकं पठतु वधूर्भक्तिमती चैनामर्चिता मा तपोवनात् प्रयता प्रातरन्वेतु सायं प्रत्युद्व्रजेदपि तदेव अत्र किमपि अस्ति वा? तपोवनम् इति एकमस्ति भक्तिमति नास्ति खलु तपसः वनं तपोवनम् अन्यत् किमपि अत्र नास्ति भक्तिमति भक्तिः अस्याः अस्ति इति भक्तिमति पुस्तके अत्र समासः नास्ति तत् मतुबन्तं रूपम् इति वक्तुम् इत्याप्रसादाद अस्यास्त्वं परिचर्यापरो भव इत्याप्रसादादस्यास्त्वं परिचर्यापरो भव इत्याप्रसादादस्यास्त्वं परिचर्यापरो भव अविघ्नमस्तु ते स्थेयाः पितेव धुरिपुत्रिणाम् अविघ्नस् अविघ्नमस्तु अविघ्नमस्तु ते स्थेयाः पितेव धुरिपुत्रिणाम् अविघ्नमस्तु ते स्थेयाः पितेव धुरिपुत्रिणाम् अविघ्नमस्तु ते स्थेयाः पितेव धुरिपुत्रिणाम् आ, आ, इति आ, आ आ प्रसाद प्रसा प्रस प्रसादात् हम्म, अस्याः त्वं परिचर्यापरः परिचर्यापरः भव हम्म, अविघ्नम् अस्तु ते स्थेयाः पितेव पिता पिता इव हम्म, धुरि पुत्रिणाम् हम्म,
आम्, भव अस्तु भव भव कः भव अस्तु आ, आ, परिचर्यापरः भव हम्म। त्वं परिचर्य अस्मात् परिचर्यापरः भव कस्मात् प्रसादात् आप्रसादात् आप्रसादात् हम्म। इति हम्म। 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 आप्रसादात् त्वं परिचर्यापर हम्म। कस्याः आप्रसादात् अस्याः हम्म। हम्म। अस्तु किमस्तु आ, अविघ्नम् अस्तु कस्य विघ्नमस्तु कस्य ते अविघ्नमस्तु ते अविघ्नमस्तु स्थेयाः ते आ, आ, कस्मिन् धुरि कस्मिन् केषां धुरि पुत्रिणां पिता इव तर्हि इति अस्याः आप्रसादात् त्वम् अस्याः परिचर्यापरः भव इत्यपि वक्तव्यं तर्हि इति त्वम् आप्रसादात् अस्याः परिचर्यापरः भव ते अविघ्नमस्तु पिता इव पुत्रिणां धुरि स्थेयाः हम्म? हम्म। हम्म। किं स्थेयात् स्थेयास्तां स्थेयासुः स्थेयाः स्थेयास्थम् आशीर्लिङ्गि आशीर्लिङ्गि ष्ठागतनिवृत्तौ इति धातोः तर्हि एवम् इति उक्तवान् किमिति उक्तवान् वसिष्ठः इत्युक्तौ आप्रसादात् यावत्पर्यन्तम् अस्याः प्रसन्नता भवति तावत्पर्यन्तम् अस्याः परिचर्यापरः भव नाम अस्याः धेनोः किं शुश्रूषापरः भव नाम इयं यत्र गच्छति तत्र गच्छतु यत्र तिष्ठति तत्र तिष्ठतु यत्र उपविशति तत्र उपविशतु यदा उपविशति तदा उपविशतु इत्यादिकं शुश्रूषा लक्षणं भव ते अविघ्नमस्तु अस्मिन् कार्ये तव विघ्नानि मास्तु विघ्नः न भवेत् पिता इव नाम भवान् यथा इदानीम् इतः परं त्वत् पुत्राः अपि अ, त्वत्सदृशः भवन्तु इति नाम अत्र किमुच्यते पिता इव नाम यथा पिता तद्वत् पुत्रिणां धुरि नाम पुत्रिणां नाम किं सत्पुत्रवतां धुरि नाम सत्पुत्रवतां धुरि नाम अग्रे अग्रे नाम किम् अस्ति पुत्रवन्तः ये भवन्ति तेषु अग्रगामी नाम लीडिङ्ग् इत्युच्यते खलु तादृशं तद्वत् तव इव त्वत्पुत्राः अपि एवमेव सत्पुत्रतां प्राप्नुवन्तु इति उच्यते अवगतम् इल्ल so hereafter you are going to get the outcome of progeny you will then become satputravan so you will have good children okay satputravan so like pita once you have children you will become father so like father your children will also be leading in amongst people who are having children good children so धुरि it is only धुरि not नाम you it is only not you that you will be having I mean may you have children but your children may also have children धुरि धुरी धुरी नाम अग्रे भूः अग्रे
अग्रे इत्यस्मिन् अर्थे प्रकृतिविभक्ति। अवगतम्? अ, इति अव्ययपदम् आ अव्ययपदम् प्रसादात् अकारान्त पुंलिंग प्रसाद शब्दस्य पंचमी विभक्ति एकवचनान्तं रूपम् अस्याः दकारान्त मकारान्त स्त्रीलिंग इदं शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपम् स्याम वा? त्वं एतत् त्वं दकारान्त त्रिषु लिङ्गेषु युष्मत् शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं परिचर्यापरः अकारान्त पुंलिंग परिचर्यापर शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं भव किमिति? भव भूधातोः लटि मध्यमपुरुषे एकवचनान्तं। किं किं? भव, भवतु, भवतात्, लोटि, सारी लोट लोट लकार लोटि मध्यमपुरुषे एकवचनान्तं भवति। अविघ्नम् अकारान्त पुंलिंग अविघ्न शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपम् अस्तु अव्ययपदं ते दकार अस्तु, अस् ओ असभु असभुवि धातोः धातोः लोटि मध्यमपुरुष अस्तु प्रथमपुरुषे एकवचनं। प्रथमपुरुषे एकवचनं ते दकारान्त त्रिषु लिङ्गेषु युष्मत् शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं स्थेयाः घतनिवृत्तौ इति धातोः आशीर्लिङ्गे मध्यमपुरुषे एकवचनं। पिता ऋकारान्त पुंलिंग पितृशब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपम् इव अव्ययपदं धुरि रेफान्तः धूर् शब्दः रेफान्त पुल्लिङ्गे धूर् धूर् शब्दः धूर् शब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपं पुत्रीणां पुत्रीणां इकारान्त नकारान्तः पुत्रिन् ज्ञानिन् इति वदति, गुणिन् इव। पुत्री पुत्रिणो पुत्रिणः, पुत्रः अस्य अस्ति इति पुत्री, इनि प्रत्ययः, मत्यर्थे इनि प्रत्ययः। यथा भक्तिमती इत्यस्ति खलु, भक्तिः अस्याः अस्ति इति, तस्मिन्नेव अर्थे इनि प्रत्ययः अपि भवति। अत्र प्रशंसायाम् इनि प्रत्ययः इति उच्यते, तथापि इनि प्रत्ययः वस्तुगत्या मत्वर्थीयः इनि प्रत्ययः इति उच्यते। नाम मतुपः यः अर्थः सः, नाम वैशिष्ट्यम् इत्यस्मिन् अर्थे इनि। गुणी नाम किं? गुणः यस्य अस्ति सः गुणी, तर्हि वैशिष्ट्यम् इत्यर्थः। ज्ञानं यस्य अस्ति सः ज्ञानी, तत्रापि वैशिष्ट्यम् अस्ति। इनि प्रत्ययस्य वैशिष्ट्यम् प्रायः। नकारान्त पुंलिंग पुत्रिन् शब्दस्य षष्ठी विभक्ति बहुवचनान्तं रूपम् परिचर्यायां परः परिचर्यापरः எந்த விபக்தி? सप्तमी। सप्तमी तस्मिन् परः तत्परः न विघ्नं न विघ्नं अविघ्नं। इत्याप्रसादादस्यास्त्वं परिचर्यापरो भव अविघ्नमस्तु ते स्थेयाः पितेव धुरिपुत्रीणाम्